कार्यक्रमस्य प्रस्तुतिं विविधाजनिताभव्याश्च कुर्वन्ति। अद्य सर्वविशेषकार्यक्रमस्य संस्कृतसंवादः। हे भव्ये, सुप्रभातम्। सुप्रभातं विनिते, कथमस्ति? अहं कुशलिनी अस्मि। तव हस्ते किमस्ति? त्वं न जानासि? इदम् अस्माकं त्रिवर्णः ध्वजः। किमर्थम् एतत् नयसि? अस्माकं विद्यालये गणतन्त्रदिनोत्सवः भविष्यति, ततं नयामि। हे भव्ये, विनुते किं भाषणं कृतः? गणतन्त्रदिनोत्सवविषये भाषणं कुर्मः। उत्तमं। भारतदेशस्य राज्यसः अस्मिन् एव दिने एव कार्यालये आगतः। अस्मिन् दिने किं किं कुर्वन्ति? विद्यालये प्राचार्य ध्वजारोहणं करोति। प्राचार्यः छात्रस्य सन्देशं प्रेषयन्ति। विविध सांस्कृतिककार्यक्रमाः अपि भवन्ति। अहम् अपि आगच्छामि वा? अवश्यम् आगच्छन्तु। सर्वे मिलित्वा गच्छामः। जयतु जयतु भारत माता, जयतु जयतु भारत माता, जयतु जयतु भारत